अभिवादये अहमस्मि पंकज कुमार मिश्रः स्वागतमत्र भवतां भवतीनां च दूरदर्शन वार्ता प्रसारणेस्मिन् अथ वार्ताः ह्यः एकविंशति तिथौ जगति प्रथमः अन्ताराष्ट्रिय योग दिवसः आमानितः अनेनैव अतिप्राचीनस्य योगस्य प्रवेशः नूतन युगे जातः रविवासरीयोऽयं दिवसः ऐतिहासिको दृष्टः पूर्वतः पश्चिमपर्यन्तम् उत्तरतश्च दक्षिणपर्यन्तं जगतः 92,000 विभिन्नेषु नगरेषु योगदिवसः समायोजितः नवदिल्ल्यां राजपथे 35,000+ उत्साहिनो जनाः युगपदेव योगाभ्यासं कृतवन्तः संयुक्तराष्ट्रमुख्यालयादारभ्य टाइम्स स्क्वायर पर्यन्तं योगध्वनिः प्रतिध्वनितः भारतस्य आर्षपरम्परामिमाम् अशेष जगतः जनाः अभिनन्दितवन्तः संयुक्तराष्ट्रे योगमङ्गीकृत्य समायोजिते कार्यक्रमे विदेशमन्त्रिणा सुषमा स्वराजेन पुनः प्रतिपादितं यत् वसुधैव कुटुम्बकम् इति कथनमिदं च योगेनैव अन्वर्थतां याति प्रस्तूयन्ते तावत् काश्चन द्रुतवार्ताः अन्ताराष्ट्रिय योग दिवसावसरे भारतेन गिनीज विश्व कीर्तिमान द्वयं स्थापितम् प्रथमं बृहत्तम योग कक्षायै अपरं च कार्यक्रमे 84 देशानां नागरिकाणां सहभागित्वाय राजधान्यां दिल्ल्यां योगमुपलक्ष्य अन्ताराष्ट्रिय सम्मेलनम् आयोजितं द्विदिवसीयेऽस्मिन् सम्मेलने विश्वस्य योग गुरवः सहभागित्वमावहन्ति प्रधानमन्त्रिणा नरेन्द्रमोदिना नवदिल्ल्याम् अन्ताराष्ट्रिय योग दिवस कार्यक्रमाणां शुभारम्भो विहितः अत्रावसरे तेन प्रोक्तं यत् मानवानाम् आन्तरिक विकासाय योगस्य सुतरां महत्त्वं विद्यते प्रधानमन्त्रिणा अन्ताराष्ट्रिय योग दिवसः नूतन युगारम्भ सूचकत्वेन ख्यापितः तेन एतदर्थं संयुक्तराष्ट्रं समर्थकराष्ट्राणि च अभिनन्दितानि राष्ट्रपतिना प्रणव मुखर्जिना डिण्डिमघोषपूर्वकं योगाभ्यासारम्भो विहितः योगं मानवतायै आवश्यकं प्रतिपाद्य तेनोक्तं यत् अयं न केवलं रोगान् दूरीकरोति अपि तु तेभ्यः त्रायते अपि अन्ताराष्ट्रिय योग दिवसावसरे संयुक्तराष्ट्रमुख्यालये समायोजिते समारम्भे विदेशमन्त्रिणा सुषमा स्वराजवर्यया आध्यक्ष्यं विहितम् तत्र बान् की मूनः सैम कुटेसा तुलसी गावाडः श्री श्री रविशङ्करः अन्ये च राजनीतिज्ञाः उपस्थिताः आसन् गृहमन्त्री राजनाथ सिंहः अन्ताराष्ट्रिय योग दिवसावसरे लखनऊ नगरे भाजपाध्यक्षः अमितशाहः पटनायां मानव संसाधन विकास मन्त्री स्मृति ईरानी शिमलायां केन्द्रीय मन्त्री हरसिमरत कौरश्च अमृतसरे समायोजितेषु योग कार्यक्रमेषु सहभागित्वम् आवहन् राजस्थान हरियाणा मध्यप्रदेश छत्तीसगढ़ झारखण्ड गुजरातादि राज्यानां मुख्यमन्त्रिणः अपि योग कार्यक्रमेषु सहभागित्वं निरवहन् भारतीय सैन्यबलैः विश्वस्य सर्वोच्च युद्धक्षेत्रात् सियाचिनात् दक्षिण चीनसागरं यावत् विभिन्नेषु स्थलेषु योग कार्यक्रमेषु सहभागित्वं निर्व्यूढम् दिल्ल्याः अन्यतमेन न्यायालयेन तथोक्त मुधा योग्यतोपाधिपत्र सन्दर्भे दिल्ल्याः प्राक्तन विधिमन्त्री जितेन्द्र सिंह तोमरः तिहाड़ कारागारं प्रेषितः वार्ता संसकरणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात्तावत् मङ्गलम्